श्रीभटुकभैरवस्तवराजस्तोत्रम्। कैलासशिखरासीनं देवदेवं जगद्गुरुं शङ्करं परिपप्रच्छ पार्वती परमेश्वरम्। श्रीपार्वत्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रागमादिषु आपदुद्धारणं मन्त्रं सर्वसिद्धिप्रदं नृणाम् सर्वेषां चैव भूतानां हितार्थं वाञ्छितं मया विशेषतस्तु राज्ञां वै शान्तिपुष्टिप्रसाधनम्। अङ्गन्यासकरन्यासबीजन्याससमन्वितं वक्तुमर्हसि देवेश मम हर्षविवर्धनम्। श्रीभगवानुवाच शृणु देवि मगामन्त्रम् आपदुद्धारहेतुकम् सर्वदुःखप्रशमनं सर्वशत्रुनिबर्हणम् अपस्मारादिरोगाणां ज्वरादीनां विशेषतः नाशनं स्मृतिमात्रेण मन्त्रराजमिमं प्रिये ग्रहराजभयानां च नाशनं सुखवर्धनम्। स्नेहात् वक्ष्यामि ते मन्त्रं सर्वसारमिमं प्रिये सर्वकामार्थदं मन्त्रं राज्यभोगप्रदं नृणाम्। प्रणवं पूर्वमुच्चार्य देवि प्रणवमुद्धरेत् बटुकायेति वै पश्चात् आपदुद्धारणाय च कुरुद्वयं ततः पश्चात् बटुकाय पुनः क्षिपेत्। देवि प्रणवमुद्धृत्य मन्त्रराजमिमं प्रिये मन्त्रोद्धारमिमं देवि त्रैलोक्यस्यापि दुर्लभम्। अप्रकाश्यमिमं मन्त्रं सर्वशक्तिसमन्वितम् स्मरणादेव मन्त्रस्य भूतप्रेतपिशाचकाः विद्रवन्ति भयार्था वै कालरुद्रादिव प्रजाः। पठेत्वा पाठयेत्वापि पूजयेत्वापि पुस्तकम् नाग्निचौरभयं वापि ग्रहराजभयं तथा न च मारीभयं तस्य सर्वत्र सुखवान् भवेत्। आयुरारोग्यमैश्वर्यं पुत्रपौत्रादिसम्मतः भवन्ति सततं तस्य पुस्तकस्यापि पूजनात्। श्रीपार्वत्युवाच य एष भैरवो नाम आपदुद्धारको मतः त्वया च कथितो देव भैरवः कल्प उत्तमः। तस्य नाम सहस्राणि अयुतान्यद्भुतानि च सारमुद्धृत्य तेषां वै नामाष्टशतकं वद। श्रीभगवानुवाच यस्तु सङ्कीर्तयेदेतत् सर्वदुष्टनिबर्हणो सर्वान् कामानवाप्नोति साधकः सिद्धिमेव च। शृणु देवि प्रवक्ष्यामि भैरवस्य मगात्मनः आपदुद्धारकस्येह नामाष्टशतमुत्तमम्। सर्वपापहरं पुण्यं सर्वापत्तिनिवारकम् सर्वकामार्थदं देवि साधकानां सुखावगम्। देगान्यसनं चैव पूर्वं कुर्यात् समाहितः भैरवं मूर्ध्नि विन्यस्य ललाटे भीमदर्शनो अक्ष्णोर्भूताश्रयं न्यस्य वदने तीक्ष्णदर्शनम्। क्षेत्रपं कर्णयोर्मध्ये क्षेत्रपालं हृदिन्यसेत् क्षेत्राख्यं नाभिदेशे च कट्यां सर्वाघनाशनम्। त्रिनेत्रमूर्वोर्विन्यस्य धङ्गयो रक्तपाणिकम् पादयोर्देवदेवेशं सर्वाङ्गे वटुकं न्यसेत्। एवं न्यासविधिं कृत्वा तदनन्तरमुत्तमम् नामाष्टशतकस्यापि छन्दोऽनुष्टुग्भुताहृतम्। मृगदारण्यको नाम ऋषिश्च परिकीर्तितः देवता कथिता चेकसद्भिर्वटुकभैरवः। धर्मार्थकाममोक्षेषु विनियोगप्रकीर्तितः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः तदक्षेत्रपालश्च क्षेत्रज्ञक्षत्रियो विराट् श्मशानवासी मांसाशी कर्पराशी मकान्तकृत् रक्तपः प्राणपः सिद्धः सिद्धिदः सिद्धसेवितः करालः कालशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणि खड्गपाणि कङ्काली धूम्रलोचनः अभीरुर्भैरवो भीरुगो भूतपो योगिनीपतिः धनदो धनहारी च धनपः प्रतिभाववान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रत्रिशिखी च त्रिलोकपात् त्रिवृत्तनयनो डिम्बः शान्तः शान्तजनप्रियः वटुको वटुकेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिः हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तमोमयः कलाधारः सर्पयुक्तः सशीशिकः भूधरो भूधराधीशो भूपतिर्भूधरात्मकः कङ्कालधारी मुण्डी च व्यालयज्ञोपवीतवान् जृम्भणो मोगणस्तम्भी मारणक्षोभणस्तथा शुद्धनीलाञ्जनप्रख्यदेगो मुण्डविभूषितः बलिभूतात्मा कामी कामपराक्रमः सर्वापत्तारको दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिकान्तः कामिनी वशकृत्वशी सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुप्रभाववान् अष्टोत्तरशतं नाम भैरवस्य मघात्मनः मया ते कथितं देवी रहस्यं सर्वकामिकम् य इदं पठति स्तोत्रं नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चित् न रोगेभ्यो भयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नोति मानवः क्वचित् पातकानां भयं नैव पठिस्तोत्रमनन्यधीः मारी भये राजभये तथा चौराग्निजे भये औत्पातिके मघाघोरे यथा दुःस्वप्नदर्शने बन्धने च तथा घोरे पठिस्तोत्रं समाहितः सर्वे प्रशमनं यान्ति भयात् भैरवकीर्तनात् एकादशसहस्रं तु पुरश्चरणमुच्यते त्रिसन्ध्यं यः पठेत् देवी संवत्सरमतन्द्रितः ससिद्धिं प्राप्नुयात् इष्टां दुर्लभम् अपि मानुषः षण्मासान् भूमिकामस्तु स जप्त्वा लभते महीं राजा शत्रुविनाशाय जपेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव नाशयत्येव शत्रवान् जपेन्मासत्रयं रात्रौ राजानं वशमानयेत् धनार्थी च सुतार्थी च धारार्थी यस्तु मानवः पठित्वारत्रयं यद्वा वारमेकं तथा निशि धनं पुत्रांस्तथा धारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवि सत्यं न संशयः यान् समीहते कामांस्तान् तानाप्नोति निश्चितम् अप्रकाश्यमिदं गुह्यं न देयं यस्य कस्यचित् सत्कुलीनाय शान्ताय ऋजवे दम्भवर्जिने दद्यास्तोत्रमिदं पुण्यं सर्वकामफलप्रदम्। ध्यानं वक्ष्यामि देवस्य यथा ध्यात्वा पठेन्नरः। ॐ शुद्धस्फटिकसङ्काशं सहस्रादित्यवर्चसम् अष्टबाहुं त्रिनयनं चतुर्बाहुं द्विबाहुकम् भुजङ्गमेकलं देवम् अग्निवर्णशिरोरुगम् दिगम्बरं कुमारीशं वटुकाख्यं मगाबलम् खट्वाङ्गमसिपाशं च शूलं चैव तथा पुनः डमरुं च कपालं च वरदं भुजगं तथा नीलजीमूतसङ्काशं नीलाञ्चनजयप्रभं दंष्ट्राकरालवदनं नूपुराङ्गदभूषितम् आत्मवर्णसमोपेतसारमेयसमन्वितम् ध्यात्वा जपेत्सु संहृष्टः सर्वान् कामानवाप्नुयात्। एतत् श्रुत्वा ततो देवी नामाष्टशतमुत्तमम् भैरवाय प्रकृष्टा भूत् स्वयं चैव महेश्वरी। बटुकभैरवस्तवराजस्तोत्रं सम्पूर्णम्।